कल्पाय च नमो जघन्याय दक्षेण्याय जनमवर्भर्याय दकल्याय च नमः तावसान्याय च नमोऽवन्याय चकक्ष्याय च नमः श्रवाय च प्रदुश्रवाय जनम आशुषेनाय चासुरथाय च नमः सूराय चावबिन्दने च नमो भर्मिणे चव रुदिने च नमो चकवचिने च नमः श्रुताय च श्रुतधेनाय च नमो दुन्दुभ्याय चाहन्याय च नमो दृष्णवेद च नमो दूताय च प्रहिताय च नमो धनमो तेषु जनमस्तीक्ष्णे च वेदायुधिने च नमस्वायुधाय च सुदन्वणे च नमसृत्याय च पत्याय जनमक्कात्याय चित्याय जनमसोत्याय च रस्याय च नमो नाद्याय च वै दन्ताय च नमःकूप्याय चावत्याय च नमो वर्ष्याय स्याय ध नमो मेध्यायद विद्युत्याय ध न मयि त्रियाय ध्याय धनमो वात्याय धेश्म्याय धनमो वास्तव्याय त वास्तुपायधा नम सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नम शंगाय च पशुपत च नम भुग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हंत्रे च हनीय दे च भवे च नम शंकराय च मयस्कराय च नम

नम हिण्याय प्रपच्याय च नम किय दक्षयनाय च नम कवर्दिने च पुलंगय च नमो गोट्याय चरण्याय च नम स्तल्प्याय जगेट्याय च नम काट्याय जगत्परेष्ठाय च नमो आरण्याय च निवेश्याय च नम सव्याय च रजस्याय च नम शुष्क्याय च हरित्याय च चनमो भगुरमाना यचा बिखरते चनमा आँखी दते चनप्रची दते चनमो बक्की रिके प्योर देवाना दुम्छला थे दुम्छला थे प्यो नमो बिखीन नमो विचिन्वक्केभ्यो बके प्योर नमा अनेर हदे प्योर नमा आमी बके द्रापे अंदरसपते दरिद्रनीलोहिता येषाम् पुरुषाणामेषाम् पशूनाम् मा भेर्मा रोमो येषां किञ्च नाम ते या ते रुद्र शिवा धनुः विश्वा शिवा विश्वाः भेजि शिवा रुद्रस्य भेजजि तया नो मृड जीवसे हिमाकुं रुद्राय तव से क्षयद्वीराय प्रभरामहे मतिम् यथा न चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्नम् मृडानो रुद्र तनो मयस्कृति क्षयत्तीराय नमसा विधेमते पिता रुद्र प्रणीतौ मानो महान्तमुतमानो मुतमानो अर्भगम् मानोवधि पिता मानस्थेत नए मन आयुषि मनो घोषुम अश्वेष वीरान्म रुद्रभावीर हिष्व को नम सा विधेमते हराते गोत पूर्वक् वीराय सुम स्मे अस्त रक्षाजनो अति देव ब्रोह्यता च नः शर्म यच्छद्विपर्हा सु हि श्रुतम् कर्त नै युवानम् मृगन्न रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धु सेनाः परिणो रुद्रस्य हेतुर्तृण त्वपरि द्वेषस्य

सा धामी जाना भगवत्प्राची नाम का गृधि सहस्रानि सहस्रजोये रुद्र अधिभूम्या तेज आगम दहक्रयाजने वदनवाणी दन्मसे अस्मिन् महच्चर्णवे अंतरिक्षे भवादि नीलग्रीवासि दिगंठा सर्वा अदक्ष माथरा ग्रीवाशिग्रंथा दिव्राउप ये वृक्षे सत्ंजरा ग्रीवा विलोहिता ये भूता शिखा चक्र भर्ति ये अन्नु विध्य पात्र ये पता चयाुद ये तीर्था प्रचरने सृगा बंटोनी

धामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना नृत्यर्मुक्षीयमामृता दे यो, यो, यो रुद्रो अग्न यो अक्षुयभो जेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु

द्रो मिश्रत नमो रुद्रा विष्णे मृत्यु में पाही ओ शाति शांति शां अक्ना विष्णु शोष से मधंतु वांगि वांगिरा वाजे भिरागत

आत्मा च में तनोर्त में शर्म च मे वर्म चमे गये तान चमे बलो गुंज में शरीरान चमे ज्यन्त महाधिपत मे मनुष्ठ मे भावस्तमें वस्तमे जेमाचमे महिमाचमे मे महिमाच वर्षमाचमे त्राहुयाचमे पृथ्वि मे बष्मा च मे राहुयाच मे वृद्ध मे वृद्धिस्त मे सत्यंत मे श्रद्धा च क्रीडा च मे मोद मे सात मे

ञ्चमे मयश्च मे प्रियञ्चमे नोकामश्च मे कामश्च मे लोमस्त मे भद्रञ्च मे श्रेयस्त मे वस्यस्त मे यशस्त मे भगश्च मे द्विनञ्चमे यन्ताच मे दत्ताच मे क्षेमाश्च मे त्रुतिष्ठमे विश्वञ्चमे महत्तमे संविच्च मे ज्ञातञ्चमे सोस्त मे प्रसोस्त मे क्षीरञ्च मे लयश्चमृतञ्च मे मृदञ्च मे यक्षञ्च मे नावयस्त वाचुश्च मे दीर्घा युत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे सुजनञ्च मे सुषा च मे

च मे तिला च मे मुद्गा च मे कल्वाच मे गोधूमा च मे मसुरा च मे प्रियङ्गवच्च मे न मे श्यामागा मे नीमारा मे

చ శ శక్తిష్ట మేర్త మయే మితిష్ట మే గతిష్ట మే अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे भोगा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे त्वक्ता च महीन्द्रश्च मे धाता च महीन्द्रश्च मे विष्णुश्च महीन्द्रश्च मे श्विनौ च महीन्द्रश्च मे मरुदश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मेऽन्तरिक्षं च महीन्द्रश्च मे द्यौत महीन्द्रस्त मे दिधस्त महीन्द्रस्त मे मूर्धात महीन्द्र मे प्रतिथ महीन्द्रस्त गुंसोस्त रस्मिस्त मेधाभ्यस्त मेधिपदस्तमौ पागुंसमेन्द्रवायवश्च मे मैत्र्या वरुणश्चिनश्च मे प्रति प्रस्थानश्च मे शुक्रश्च मे मन्तितमाग्रहणस्तमेवैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुग्रहाश्च मे धिग्रास्वग्नस्तमेव देवश्च महेन्द्र

दक्ष में पुरा च में बदार चमे बभ्रच सगा स्वच में

गर्भात् च मे वच्चात् च मे त्रिवच्चमे त्रिवीतमे दिक्त्वात् मे दित्यो हितमे पञ्चाविच्चमे पञ्चावीचमे त्रिवच्चस्य मे त्रिवच्चात् मे तुर्यवाच्चमे तुर्यो हितमे पट्टवाच्चमे पट्टो हितमे वक्षात् मे वसात् मे रजवच्चमे वेहच्चमे नद्वाच्चमे धेनुच्चम आयुर्यक्केन कल्पदां प्राणो यक्केन कल्पदां पाणो यक्केन कल्पदां கல்பதே கல்பதாஸ் யேன கல்பதாம் மனோயே கல்பதாம் வாதத ஆத்மா யேன கல்பதாய் யேன கல்பதா